सादरं वन्दनानि। संस्कृतसम्भाषणस्य महत्त्वं। भाषा इत्यस्य अर्थः भाष्यते अनया इति भाषा। एकस्याः भाषायाः अतिप्रमुखं लक्ष्यं तु विचारविनिमयः एव। भावाभिव्यक्तिं तु कर्तुं योग्या सद्भाषा। लेखनं पठनम् इत्यादयः अंशाः तु अनन्तरमेव प्राधान्यमर्हन्ति। संस्कृतमेका पूर्णा भाषा अस्ति। तया भाषया विचारभावाभिव्यक्तिं तु सुसाध्यं भवति। एकस्मिन् काले भारते सर्वेपि मनुष्याः अनया देववाण्या एव सम्भाषणम् अकुर्वन्। तस्मिन् काले वाणिज्यस्य माध्यमं संस्कृतमासीत्, शिक्षायाः माध्यमं संस्कृतमासीत्, व्यापारस्य, प्रबोधनस्य, बौद्धिकचर्चायाः अनुष्ठानस्य एव सर्वेषामपि माध्यमभाषा संस्कृतमासीत्। यदा वयं संस्कृतेन सम्भाषणं कुर्मः मनसि एकः आत्मविश्वासः जागरितः भवति। अहं संस्कृतं जानामि, संस्कृतछात्रः इति मनसि कर्तव्यबोधस्य जागरणं भवति। यदा वयं संस्कृतबान्धवाः संस्कृतेन सम्भाषणं कुर्मः तदा अन्ये जनाः अपि शृण्वन्ति, पश्यन्ति च। तेषां मनसि अपि संस्कृतस्य विषये आसक्तिम् उत्पन्ना भवति। पुनः संस्कृतसम्भाषणेन संस्कृतभाषायाः पुनरुज्जीवनं भवति। संस्कृतस्य सुगन्धः पुनः अपि सर्वत्र प्रसृता भवति। अतः वयं संस्कृतछात्राः एवम् एकं सङ्कल्पं स्वीकुर्मः। अहं प्रतिदिनं संस्कृतेन सम्भाषणं करोमि। यदा कदापि वा भवतु, यत्र कुत्रापि वा भवतु, अहं संस्कृतस्य ध्वनेः उच्चारणं करोमि। अग्रिमे काले अपि भारते संस्कृतस्य उच्चध्वनिः सर्वेषु क्षेत्रेषु भवितुं प्रार्थयन् विरमामि। जयतु संस्कृतभाषा।